श्रुतिमूलम्। अधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उण ऋलुक् ए ओं ऐ औच् हयवरट् लण् न्यमगणनं जभै घडदश जवगडदश ख फ च ट त चटतौ कपै शशसर्हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। सप्तमोऽध्यायः द्वितीयः पादः। वैष्णवी अस्ति वा? आम् महोदय। शिचिवृद्धिः परस्मैपदेषु शिचिवृद्धिः परस्मैपदेषु शिचिवृद्धिः परस्मैपदेषु अतोल्रान्तस्य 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 वदव्रजहलन्तस्य चः वदव्रजहलन्तस्य चः वदव्रजहलन्तस्य चः नेटी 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 न्यहन्तक्षणश्वसजाग्र ह्म्यन्तक्षणश्वसजाग्र ह्म्यन्तक्षणश्वसजाग्र निश्वेदिताम् निश्वेदिताम् निश्वे निश्वेदिताम् निश्वेद निश्वेदिताम् ऊर्णोतेर्विभाषा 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 अतोहलादेर्लघोः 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 नेड्वशीकृति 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 तितुत्रथ तितुत्रत तितुत्रत थसि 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 सुसरकसेषु च सुसरकसेषु च सुसरकसेषु च तितुत्रतथ सिसुसरकसेषु च तितुत्र तथ सिसुसर सिसुसरकसेषु च तितुत्र तथ सिसुसरकसेषु च एका च उपदेशेऽनुदात्तात् एका च उपदेशेऽनुदात्तात् एका च उपदेशेऽनुदात्तात् श्रुकः किति श्रुयुकः किति श्रुयुकः किति शनिग्रहगुहोश्च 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 कृसृभृवृस्तुदृश्रुश्रुवो लिटि कृसृभृवृस्तुदृश्रुश्रुवो लिटि कृसृभृवृस्तुदृश्रुश्रुवो लिटि श्वीदितो निष्ठायाम् श्वीदितो निष्ठायाम् श्वीदितो निष्ठायाम् यस्य विभाषा यस्य विभाषा यस्य विभाषा आदितश्च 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 विभाषाभावादिकर्मणोः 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 स्वान्तध्वान्तलग्नमिम्लिष्ट क्षुब्धस्वान्तध्वान्तलग्नं लिष्ट क्षुब्धस्वान्तध्वान्तलग्नं लिष्ट विरिब्धपाण्टबाढानि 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 मन्थमनस्तमस्सक्त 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 अविस्पष्टस्वर अनास्पष्टस्वरानायास अविस्पष्टस्वरानायास अविस्पष्टस्वरानायास भृशेषु भृशे भृशेषु भृशेषु क्षुब्धस्वान्तध्वान्तलग्नमिष्ट विरिब्धफाण्टबाढानि मन्थमनस्तमस्सक्ताविस्पष्टस्वरानायासभृशेषु स्वा
शुभ क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु धृषिषसि वैयात्ये धृषिषसि वैयात्ये धृषिषसि वैयात्ये दृढस्थूलबलयोः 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 प्रभौ परिवृढः प्रभौ परिवृढः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः कृच्छ्रगहनयोः कषः कृच्छ्रगहनयोः कषः घुषिरविशब्दने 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 अर्देस्सन्निविभ्यः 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 अभेश्चाविदूर्ये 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 नेर नेरन सॉरी नेरध्ययने वृत्तम् णेरध्ययने वृत्तम् णेरध्ययने वृत्तम् वा दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः वा दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः वा दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वनाम् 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 हृषेर्लोमसु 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 अपचितश्च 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 हृह्वरेश्चन्दसि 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 अपरिहृताश्च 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 सोमेह्वरितः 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 ग्रसितस्कभितस्थभितोत्तभित ग्रसितस्कभितस्तभितोत्तभित ग्रसितस्कभितस्तभितोत्तभित चत्तविकस्ताविशस्तृ चत्तविकस्त महोदय अत्र दीर्घ दीर्घः नास्ति विकस्तविशस्तृ काशिक आल्सो गिव्स् दट् दिस् आडियो बटन् डजन्ट् वर्क् ओन्लि कार्यं करोति वा सो केन् यु चेक् वेदर् वाट् इस् अवर् पवन् महोदय विशस्ता सारी विकस् Has he used Vikasta or Vikasta? Can somebody tell, hear the audio and let me know, please? Because in mine, the audio is not working. Sir, it is Vishasta. Can you, 1 minute. Venkateswaran Gopala. Yes, sir. Once more, you play that, please. Yeah, I will play that. The dish for 34. So it is Vishasta, yes, Vikasta. Dirga is told. Yeah, and I also thought I understood even in the audio Vikasta is being told. Except that Dirga, I think Vishastra is okay. So we'll still Grasitas Kabhitas Tabhito Tabhita. Grasitas Kabhitas Tabhito Tabhita.
ग्रसितस्कभितस्तभितोत्तभित चत्तविकस्ताविशस्त्र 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 शमस्त्रशास्त्र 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 तरुत्र तरु तरुत्र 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 वरुत्र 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 वरुत्रीरुज्ज्वल उज्ज्वलिति वरुत्रीरुज्ज्वलिति वरुत्रीरुज्ज्वलिति क्षरिति वमित्यमितीति च क्षरिति क्षमिति वमित्यमि क्षरिति क्षमिति वमित्यमितीति च क्षरिति क्षमिति वमित्यमीति वमित्यमितीति नाउ इफ यू सी क्षरिति क्षमिति सो काशिका सेज क्षमिति इज देयर सो दैट इज व्हाई दे हैव इंक्लूडेड इन द सूत्र क्षरिति क्षमिति वमीति च बट इन द पुस्तक द चौकांबा पुस्तक इट इज नॉट देयर बट डस समबडी हैव माता'स पुस्तक पुष्पा माता'स पुस्तक मम समीपे अस्ति एव हां पुष्पा माता जी व्हाट इज क्षमिति हैज शी गिवन हां तत्र चरिति क्षमिति चरिति अपि अस्ति क्षमिति अपि अस्ति अस्ति देन व्हाट इज पुष्पा माता गिवन अबाउट विकस्ता विकस्ता दीर्घमेव पुष्पा माता हैज गिवन दीर्घ राइट हां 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 पुट संख्या 122 बट आई डोंट हैव दैट विकस्ता दीर्घमेव ता इति अस्ति विकस्ता इति सो विकस्ता दीर्घ ओनली आई आल्सो थॉट बट समहाउ देयर इज सम मिस्टेक हियर आई विल चेक दिस आई विल गेट दैट रेक्टिफाइड विकस्ता इज द करेक्ट थिंग देन वी हैव वी शुड ऐड एज जानकी भगिनी यस्टरडे पॉइंटेड आउट चरिति क्षमिति Because if you see the Kashika part, Kshamiti is there. And we have checked with Mata's Pustaka also, Kshamiti, Vamit, Yamiti, Chicha. Any other issues regarding this Sutra, Sudha and Janaki Bhagini? In Chaukambiya book also, Kshamiti is there. Chaukambiya book, Chariti, Kshamiti is there. It in old book, I think it is not there. Vikastha is also, Dirga is there, Vikastha. Vikastha, Dirga is there. Vikasta Dirga is there and here Hraswa in the screen it is Hraswa. So we have to do the change in the screen Vikasta. Okay. But in Kshamiti in our old books I am following some old book. Maybe in that old book it is not there in Chaukamba. Okay. Which is why we had the doubt so we checked with Mata's book so everybody confirms it is there. Mahode also the Dirga Dikara for Shastra. The Dirga Rikara for Shastra. Adu vandu Vishastra. Yeah, it's not Dirga. It is not Dirga. It is say Visha, that's like Shamstra, Shastra, Vishastra only. It is not Vishastra. That also has to be changed in the screen. So now the correct things, two things correct to be corrected in the screen. Vikasta. Vishastra, Kshamiti. Three things have to be added. Kshamiti is there already. And sir. Oh, Kshamiti is already there. And Varutri, in Padavibhaga it is Varutri, sir, but in Varutri. But there it is Varutri, sir. It is Varutri. Padavibhaga it is Varutri only, sir, but ఉజ్వలితి క్షరితి క్షమితి వమిత్యమితి అర్ధధాతుకస్యేడ్వలాదేః आर्धधातुकस्येड्वलादेः स्नुक्रमोरनात्मने पदनिमित्ते स्नुक्रमोर
स्नुक्रमोरनात्मने पद निमित्ते स्नुक्रमोरनात्मने पद निमित्ते ग्रहो लिटि दीर्घः ग्रहो लिटि दीर्घः ग्रहो लिटि दीर्घः वृतोवा नलिनि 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 सिचि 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 च परस्मैपदेषु सिचि च परस्मैपदेषु सिचि च परस्मैपदेषु इट् सनिव इट् सनिव उत्तमम् धन्यवादः महोदय धन्यवादः